ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीवगान्धी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CHSSN मूर्ति अस्ति। परिभाषेन्दुशेखरे विभक्तौ लिंगविशिष्टाग्रहणं सूत्रे लिंगवचनमतन्त्रं नैवयुक्तमन्यसदृशाधिकरणे तथा ह्यर्थावगतिः इति तिस्रः परिभाषाः आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। युवतीः पश्य इत्यत्र अनुपपत्ति प्रदर्शनम, गार्ग्यः गार्ग्यौ इति रूपविषये अनुपपत्ति प्रदर्शनम, भृशायते इति प्रयोगः प्राप्नोति। परिभाषायाः अनित्यत्वे ज्ञापक प्रदर्शनम, अनित्यत्वे भाष्य असम्मति प्रदर्शनम तत्खण्डनञ्च इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। पूर्वस्मिन् पाठे प्रातिपदिकग्रहणे लिंगविशिष्टस्यापि ग्रहणम् इति परिभाषायाः समग्रः विचारः कृतः। सामान्यरूपेण विशेषरूपेण वा प्रातिपदिकग्रहणं यत्र भवति तत्र लिंगबोधकप्रत्ययविशिष्टस्यापि तत्वेन ग्रहणं भवति इति निरूप्य तेन अतः कृकमिकं सकुम्भपात्रकुशाकर्णीश्वरव्ययस्य इति सूत्रे कुंभशब्दे परे विधीयमानं सत्वं कुंभी शब्दे परेपि भवति, तेन अयस्कुंभी इति रूपं सिद्ध्यति इति प्रतिपादितम्। सा परिभाषा कुत्र न प्रवर्तते इति ज्ञाप् सूत्रे परिगणनं यदस्ति तत्सर्वम् अत्र ग्रन्थे ग्रंथकारेण लिखितम्, अस्माभिः स्पष्टतया तत्र अधीतञ्च। सम्प्रति प्रातिपदिकग्रहणे लिंगविशिष्टस्यापि ग्रहणम् इति परिभाषायाः स्वीकारे दोषः प्रदर्श्यते। यूनः पश्य इत्यत्रैव युवतीः पश्य इत्यत्रापि संप्रसारणं प्राप्नोति इति ग्रंथकर्तुः आशयः। तत्र एवमस्ति, युवन् शब्दस्य द्वितीया विभक्ति बहुवचने शस् प्रत्यये युवन् शस् इति स्थिते शस् इत्यत्र शकारस्य लसक्वदन्तिते इत्यनेन इत्संज्ञा तस्य लोपः इत्यनेन लोपः लोपे सति युवन् अस् इति स्थिते इदानीम् अस्प्रत्ययः असर्वनामस्थान अजादि प्रत्ययः अस्ति। अतः यचिभम् इत्यनेन भसंज्ञा भवति। भसंज्ञायां स्वयुवमघोनामतद्धिते येषां संप्रसारणं स्यात् अतद्धिते परे इत्यनेन अत्र युवन् शब्दस्य संप्रसारणं प्राप्नोति। संप्रसारणं नाम किम् इति चेत् ईग्यनः संप्रसारणं, यणः स्थाने प्रयुज्यमानः यः इक् तस्य संप्रसारणम् इति संज्ञा विहिता। इदानीम् अत्र युवन् इत्यत्र यकारः एकः यण्वर्णः अस्ति, वकारः अपरः यण्वर्णः अस्ति। अनयोः द्वयोः इदानीं संप्रसारणं प्राप्नोति। तस्याम् अवस्थायां
न संप्रसारणे संप्रसारणं संप्रसारणे परतः पूर्वस्य यणः संप्रसारणं न स्यात् इति कथनात् परस्य यणः पूर्वं संप्रसारणम् अत्र परयण् वर्णः कः अस्ति वकारः अस्ति अतः तस्य संप्रसारणं भवति संप्रसारणं नाम वकारस्य उकारः तदानीं यु उ अन् इति जाते संप्रसारणाच्च इत्यनेन संप्रसारणात् अचिपरे पूर्वरूपमेकादेशः स्यात् इत्यनेन पूर्वरूपे यु उन् अस् सवर्णदीर्घे यून् अस् मेलने यूनस् ऋत्वे विसर्गे यूनः इति रूपं भवति। पश्य इति यूनः इति द्वितीया बहुवचनम् इति बोधयितुम् अतः एवं रीत्या अत्र संप्रसारणं कृतम्। स्वयोमघो नाम तद्धिते इति सूत्रे स्वेन् युवन् मघवन् एतानि प्रातिपदिकानि सन्ति अतः प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषया अत्र प्रातिपदिकस्य विधीयमानं कार्यं लिङ्गविशिष्टस्यापि भवति इति बोधनात् युवतीः पश्य इत्यत्रापि संप्रसारणं प्राप्नोति। युवतीः इति रूपं कथं भवति इति चेत् युवन् शब्दस्य स्त्रीत्वविवक्षायां यूनस्तिः इत्यनेन तिप्रत्ययः स्त्रीप्रत्ययः युवन् ति इदानीं तिप्रत्यये परे स्वादिष्वसर्वनामस्थाने कप्रत्ययावदिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं पदसंज्ञं स्यात् इत्यनेन पदसंज्ञायां नलोपः प्रातिपदिकान्तस्य इत्यनेन युवन् इत्यत्र नकारस्य लोपे सति युवति इति भवति। तस्मात् सुप्रत्यये प्रथमा विभक्ति एकवचने युवतिः इति रूपं भवति। तत्र युवति शब्दस्य द्वितीया बहुवचने शस् प्रत्यये युवति शस् शकारस्य इत्संज्ञायां लोपे युवति अस् इति स्थिते इदानीं प्रथमयोः पौरसवर्णः इचरेण पौरसवर्णदीर्घे युवतीस् ऋत्वे विसर्गे युवतीः इति रूपं भवति। अत्रापि युवती स्यस् इत्यवस्थायां भसंज्ञायाः सत्वात् प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषया युवन् शब्दस्य विधीयमानं कार्यं युवती शब्दस्यापि भवति। अतः अत्रापि स्वयोमघो नाम तद्धिते इत्यनेन संप्रसारणं प्राप्नोति खलु इति शङ्कायां एषा परिभाषा आरब्धा अस्ति। विभक्तौ लिङ्गविशिष्टा ग्रहणम् विभक्तौ लिङ्गविशिष्टस्य ग्रहणं नास्ति इति। विभक्तिनिमित्तके कार्ये प्रातिपदिकेन लिङ्गबोधकप्रत्ययविशिष्टस्य ग्रहणं न भवति इति एषा परिभाषा बोधयति। अत्र विभक्तिनिमित्तकं कार्यमस्ति खलु संप्रसारणं येषां संप्रसारणं स्यात् तद्धितभिन्ने प्रत्यये परे इति कथनात् विभक्तिनिमित्तककार्यमेतदस्ति। अतः अत्र लिङ्गबोधकप्रत्ययविशिष्टस्य ग्रहणं नास्ति इति निर्णयात् अत्र संप्रसारणं न भवति। एवं रीत्या इदानीं यत्र युवतीः पश्य इत्यत्र संप्रसारणस्य प्राप्तिः प्रदर्शिता तत्र इदानीं संप्रसारणं न भवति इति अनया परिभाषया निश्चितमस्ति।
एषा परिभाषा वाचिनिकी वचनरूपेण पठिता। कुत्र पठिता इति चेत् भाष्ये युवोरणाकौ इति सूत्रे भाष्ये वचनरूपेण एषा पठिता अस्ति। अस्याः वाचनिकत्वात् ज्ञापकत्वं नास्ति इति भावः। शक्तिलाङ्गलाङ्कुशतोमरयष्टि घटघटीधनुष्युग्रहेरुपसंख्यानम् इति एकं वार्तिकं वर्तते। अस्मिन् वार्तिके घटघटी इति द्वयोः ग्रहणमस्ति। तत्र घट इत्येव उच्यताम्। प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य विग्रहणम् इति परिभाषया घटी इति लिङ्गबोधकप्रत्ययविशिष्टस्य विग्रहणं भवत्येव। एवं रीत्या सिद्धे घटीग्रहणं व्यर्थम्। घटीग्रहणं व्यर्थीभूय प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य विग्रहणम् इति परिभाषा अनित्या इति बोधयति। तस्याः नाम प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य विग्रहणम् इति परिभाषायाः अनित्यत्वं नाम कुत्र न प्रवर्तते इति चेत् विभक्तौ न प्रवर्तते इति तदनित्यत्वमूलिका एषा परिभाषा इति केचन वदन्ति। परं ग्रन्थकारः वदति एषा परिभाषा पृथक् परिभाषैव। युवोरणाकौ इति सूत्रे भाष्ये अस्याः परिभाषात्वेन पृथक् व्यवहारः दृश्यते। अतः एषा स्वतंत्र परिभाषा इति ग्रन्थकर्तुः नागेशभट्टस्य आशयः। तत्र हि भाष्ये एवमुक्तम् अवश्यमेषा परिभाषा अनेकफलसिद्ध्यर्थं कर्तव्या इति। अतः एषा अनित्यत्वमूलिका इत्येव न स्वतन्त्रतया एषा परिभाषा अस्ति इति भाष्यकाराणाम् आशयः इति। एवमेव इदानीम् अत्र काचित् शङ्का उदेति। ज्ञाप्रातिपदिकात् इति सूत्रे भाष्ये लिङ्गविशिष्टपरिभाषायाः दोषनिरूपणावसरे अस्यापि उल्लेखः वर्तते। प्रातिपदिकेन एष अस्यापि उल्लेखः विभक्तौ लिङ्गविशिष्टाग्रहणम् इति। अतः एतदुक्तिः अनर्थिका इति वाच्यम् इति चेत् तस्य एतल्लब्धार्थानुवादकत्वेन दोषः नास्ति। एतल्लब्धार्थानुवादकत्वमेव, अतः दोषः नास्ति इति। अत एव भाष्ये एवमुक्तं विभक्तौ चोक्तं किमुक्तं विभक्तौ लिङ्गविशिष्टाग्रहणात् इति। अन्यथा उपपदविधौ च ययोः फक् इत्यादि विभक्तिविधौ च इत्येव वदेत्। अतः एषा स्वतन्त्ररूपेण परिभाषा इति निश्चीयते। एवं विभक्तौ लिङ्गविशिष्टाग्रहणम् इति परिभाषायाः विचारः तत्र कृतः। कृत्वा इदानीं सूत्रे लिङ्गवचनमतन्त्रम् इति परिभाषायाः विचारः अत्र प्रस्तूयते। तस्यापत्यम् इति तद्धितप्रकरणे एकं सूत्रं वर्तते। तत्र तस्य अपत्यम् इति पदद्वयम् अस्ति। तस्यापत्यम् इति सूत्रेण अण् प्रत्ययः उच्यते। षष्ट्यन्तात्
कृतसन्धेः अपत्यम् इत्यर्थे उक्ताः वक्ष्यमाणाः प्रत्ययाश्च भवन्ति इति सूत्रार्थोऽपि तत्र वर्णितः। उपगोः अपत्यम् औपगवः इति उदाहरणम्। तत्र उपगो ङस् इति षष्ट्यन्तात् अपत्यम् इत्यर्थे अण् प्रत्ययः कृतः, तद्धितप्रत्ययः। अण् प्रत्यये अकारः शिष्यते। उपगु आ ङस् ङसः उपगु ङस् आ इति स्थिते विशिष्टस्य तद्धितान्तत्वेन प्राद्वीसंज्ञायाम् अवयवसुपः सुपोधातु प्रातिपदिकयोः इचनेन लुग् भवति। तदानीम् उपगु आ इति स्थिते इदानीम् अणः णित्वात् तद्धितेष्वचामादेः इचनेन आदिवृद्धिः भवति। औपगु आ ओर्गुणः इचनेन गुणे उवर्णान्तस्य भष्यगुणस्यात् तद्धिते इचनेन गुणे औपगो आ एचोयवायावः इचनेन अवादेशे औपगौ आ तद्धितान्तत्वेन प्राद्वीसंज्ञायां सुप्रत्यये ऋत्वे विसर्गे औपगवः इति रूपं भवति। तत्र इदानीम् अनुपपत्तिः का इति चेत् तस्यापत्यम् इति सूत्रे तस्य इति एकवचनमस्ति। अपत्यम् इति अपत्यशब्दस्य नपुंसक एकवचननिर्देशः अस्ति। अतः एकवचने एव नाम नपुंसकनिर्देशे नपुंसके एव अस्य सूत्रस्य प्रवृत्तिः इति लभ्यते। तथा चेत् इदानीं गर्गस्य अपत्यं गार्ग्यम् अस्मिन्नेव अधिकारे तस्यापत्यम् इत्यधिकारे एव गर्गादिभ्यो यै इति सूत्रमस्ति। अतः इदानीं गर्गस्य अपत्यम् इत्यर्थे गर्ग ङस् इति षष्ट्यन्तात् यै प्रत्यये सति गर्ग य यै इत् इत्वात् तद्धितेष्वचामादेः इचनेन आदिवृद्धौ गार्ग य यस्येति च इचनेन अकारलोपे सति गार्ग्य। विशिष्टात् सुप्रत्यये नपुंसके अमादेशे अमिपूर्वः इत्यनेन पूर्वरूपे गार्ग्यम् इति रूपं भवति। इदानीं गर्गस्य अपत्यं पुमान् इत्यर्थे पुंस्त्वविवक्षायां गार्ग्यः इति रूपं न सिद्ध्यति। कारणं नपुंसके एव गर्गस्य अपत्यम् इत्यर्थे एव भवति, नपुंसकत्वविवक्षा अस्ति इति। गर्गस्य अपत्यं पुमान् इत्यर्थे तु पुंस्त्वविवक्षा अस्ति, अतः गार्ग्यः इति रूपं न सिद्ध्यति। एवमेव गर्गयोः अपत्ये पुमांसौ गर्गयोः अपत्ये पुमांसौ इत्यत्र द्विवचननिर्देशः अस्ति। अतः अत्रापि इदानीं गार्ग्यौ इति रूपं न प्राप्नोति इति शंका उत्पन्ना। तस्याम् अवस्थायाम् एषा परिभाषा आरब्धा सूत्रे लिंगवचनमतन्त्रं। सूत्रेषु निर्दिष्टं लिंगं वचनम् अविवक्षितम् अतन्त्रम् इत्यस्य अविवक्षितम् इत्यर्थः। अतः ये सूत्रे तावत् केनचित् लिंगेन केनचित् वचनेन वा तत्र निर्देशः कर्तव्यः, तावता तत्र एकवचननिर्देशः अस्ति चेत् द्विवचने न भवति, पुल्लिंग श्री नपुंसकलिंगे निर्देशः अस्ति चेत् पुल्लिंगे न भवति इति चिन्तनं न कर्तव्यम्। अतः गार्ग्यः इति पुल्लिंगे भवति, गार्ग्यौ इति द्विवचनेपि भवति, गार्गी इति स्त्रीलिंगेपि भवति। अतः सर्वत्रापि सूत्रस्य प्रवृत्तिः भवत्येव इति निर्णीतमस्ति। अस्याः परिभाषायाः ज्ञापकमस्ति अर्धं नपुंसकम् इति सूत्रस्थं
नपुंसकग्रहणम् अर्थं नपुंसकम् इति सूत्रेण समांसवाची अर्थशब्दः क्लीबे समस्यते इत्यर्थः बोध्यते। तत्र अस्मिन् सूत्रे अर्थम् इति नपुंसकलिङ्गनिर्देशेनैव समांसवाची नपुंसकः अर्थशब्दः इत्यर्थः लभ्यते। तेन अर्धं पिप्पल्याः अर्धपिप्पली इत्यत्र नपुंसकेन अर्थशब्देन समासः भवति। ग्रामस्य अर्थः ग्रामार्थः इत्यत्र समासः न भवति। तथा च पुनः नपुंसकेन अर्थशब्देन समासविधानार्थं कृतं नपुंसकग्रहणं व्यर्थम्। व्यर्थं स तु इमां परिभाषां ज्ञापयति। ज्ञापितायां तु अर्थमिति कथनेन लिङ्गस्य अविवक्षितत्वेन नपुंसक अर्थशब्दः इत्यर्थः न लभ्यते। पुल्लिङ्ग अर्थशब्देनापि समासः प्राप्नोति। तद्वारणाय नपुंसकग्रहणं स्वांसे चरितार्थम्। अत्र केचन एवं वदन्ति, अर्थम् इति नपुंसकनिर्देशेनैव नपुंसकस्य अर्थशब्दस्य समासे सिद्धे पुनः नपुंसकग्रहणात् द्विर्बद्धं सुबद्धं भवति इति न्यायात् समांसवाचि नित्यनपुंसक अर्थशब्दस्यैव अत्र ग्रहणम्। तत्र समासविधानार्थं नपुंसक इति पदस्य आवश्यकत्वेन कथं तस्य वैयर्च्यमुक्त्वा ज्ञापकत्वम् इति तेषाम् इदं समाधानमुच्यते। यद्यपि अमरकोशे भित्तं शकलखण्डं वा पुंस्यर्धोर्धं समेंसके इत्यत्र अर्थशब्दस्य समांसवाचिनः नित्यनपुंसकत्वम् उक्तम्। एवों अयौच् इति सूत्रयोः भाष्ये ये च ह्रस्वादेशशासनेषु अर्थैकारः अर्थौकारः तयोः विधानं स्यात् इत्याशङ्क्य न वेदे नैव लोके अर्थ एकारो अर्थवोकारो वा अस्ति इत्युक्तम्। अतः नपुंसकग्रहणम् अस्याः परिभाषायाः ज्ञापकं भवत्येव इति निश्चीयते। अत्र अस्याः परिभाषायाः विषये भाष्यप्रामाण्यमपि प्रदर्श्यते। भाष्ये तस्यापत्यम् इति सूत्रे एवं विचारः वर्तते। पुल्लिङ्गेन अयं निर्देशः क्रियते एकवचनान्तेन च तेन पुल्लिङ्गादेव उत्पत्तिः स्यात् एकवचनान्ताच्च स्त्रीनपुंसकलिङ्गात् द्विवचन बहुवचनान्ताच्च इदं न स्यात् इति। तत्र वार्तिककारः एवमाह, तद्धितार्थनिर्देशे लिङ्गवचनम् अप्रमाणं तस्याविवक्षितत्वात्। तद्धितार्थनिर्देशेषु लिङ्गवचनम् अप्रमाणं लिङ्गवचनयोः अविवक्षितत्वात् इति वार्तिककारस्य आशयः। तद्यथा लौकिकं न्यायम् एकं प्रदर्शितवान्। कश्चित् अन्नार्थी शालिकलापं सतुषं सपलालमाहरति नान्तरीयकत्वात् स यावदादेयं तावदादाय तुषपलालानि उत्सृजति। तथा कश्चिन् मांसार्थी मत्स्यान् शशकलान् सकण्टकान् आहरति स यावदादेयं
तावदादाय शकलकण्टकान्युत्सृजति एवमिहापि नान्तरीयकत्वात् पुल्लिङ्गेन निर्देशः क्रियते एकवचनान्तेन च न ह्यत्र निर्देशस्तन्त्रम् इति। धान्यफलालन्यायमूलकत्वात् एषा परिभाषा युक्तिसिद्धा अस्ति। अस्याः परिभाषायाः लिङ्गांशे पूर्वम् अर्थं नपुंसकम् इति सूत्रस्थं नपुंसकग्रहणं ज्ञापकं भवति इति प्रदर्शितं। सम्प्रति वचनांशे ज्ञापकं प्रदर्श्यते। आकडारादेका संज्ञा इति सूत्रे एकग्रहणं वचनांशे ज्ञापकं भवति। यदि सूत्रगतवचनस्य विवक्षा स्यात् तर्हि संज्ञा इति एकवचननिर्देशेनैव एका संज्ञा इत्यर्थलाभे एकग्रहणं व्यर्थम्। आकडारादेका संज्ञा इति सूत्रे तद्व्यर्थीभूय इमां परिभाषां ज्ञापयति। ज्ञापितायां तु संज्ञा इत्यत्र उक्तेन एकवचनेन एकत्वसंख्यायाः अविवक्षितत्वेन एकस्याः एव संज्ञायाः प्राप्तिः न भवति। अतः तदर्थम् एकग्रहणं स्वांसे चरितार्थं भवति इति सूत्रे लिङ्गवचनमतन्त्रम् इति परिभाषायाः विचारः कृतः। सम्प्रति तृतीया परिभाषा अस्ति नैव युक्तमन्यसदृशाधिकरणे तथा ह्यर्थावगतिः इति। तस्याः परिभाषायाः विषये इदानीं विचार्यते। भृशायते इति प्रयोगविषये अनुपपत्तिः प्रदर्श्यते। भृशादिभ्यो भुव्यच्वेर्लोपश्च हलः इत्यनेन अभूततद्भावविषयेभ्यः भृशादिभ्यः भवत्यर्थे क्यं स्यात् हलन्तानाम् येषां लोपश्च इति क्यं लोपोपि विहितः। अभृशः भृशो भवति भृशायते इति उदाहरणम्। अभृशः भृशः भवति इत्यर्थे कृब्वस्तुयोगे सम्पद्यकर्तरिच्विः इत्यनेन च्विप्रत्ययः अभूततद्भाव इति वाच्यम् इति वार्तिककारवचनात् अभूततद्भावे प्रवर्तते। रात्रौ भृशाः ये नक्षत्रादयः ते दिवा क्व भवन्ति इत्यर्थे क्व दिवा भृशाः भवन्ति इत्यत्र च्विप्रत्ययः नास्त्येव। अतः भृच इत्यस्मात् इदानीं क्यं प्रत्ययः प्राप्नोति। अतः अत्रापि भृशायते इति रूपं स्यात् इति आशंकायाम् एषा परिभाषा आरब्धा। नैव युक्तमन्यसदृशाधिकरणे तथा ह्यर्थावगतिः इति। परिभाषायाः अर्थं परिशीलयामः। नैच इव च नैवौ इति द्वन्द्वसमासः। नैवाभ्यां युक्तं नैव युक्तं नैयुक्तम् इव युक्तं च यत्किंचित् पदं दृश्यते तत्र तस्माद् भिन्ने तत्सदृशे अधिकरणे द्रव्ये कार्यं विज्ञायते। हि यतः लोके तथा अर्थावगतिः अस्ति। लोके अब्राह्मणमानय इत्युक्ते ब्राह्मणभिन्नं ब्राह्मणसदृशम् आनय इत्यर्थः। तत्र सादृश्यं मनुष्यत्वेन, अतः लोष्ठकं नानेष्यति। तथा शास्त्रेपि प्रकृतसूत्रे अच्वेः इत्यत्र च्यन्तभिन्नेभ्यः च्यन्तसदृशेभ्यः क्यं भवति इति। एषा लोकन्यायसिद्धा इति लभ्यते। अस्याः परिभाषायाः अनित्यत्वं बोधयति ओषधेश्च विभक्तौ अप्रथमायाम् इति सूत्रस्थं विभक्तिग्रहणम् इति दीक्षितादयः मन्यन्ते। अत्र अप्रथमायाम् इत्यत्र नैसमासः, न प्रथमायाम् अप्रथमायाम्। अतः अनया परिभाषया
प्रथमा भिन्नायां प्रथमा सदृश्याम् इत्यर्थे सादृश्यं विभक्तित्वेन गृह्यते। तेन विभक्तौ इत्यर्थलाभे विभक्तिग्रहणं व्यर्थम्। तद्व्यर्थीभूय अस्याः अनित्यत्वं ज्ञापयति। इत्थम् अकर्तरिचकारके संज्ञायाम् इति सूत्रस्थं कारकग्रहणमपि अस्याः परिभाषायाः अनित्यत्वे ज्ञापकं भवति इति वदन्ति।